श्री गुरुकृपा निवास नूतन ग्रहेण गृहप्रवेश वास्तुशांति कर्मणि तत्रादौ निर्विघ्नता प्राप्त्यार्थे कलशाग्रहे गौरी गणपति पुण्यः वाचन वरुण पूजन इंद्रादि लोकपालक मुख्य देवतानां समेत शिखायां शिरोदिव्य वास पंचाचार्य घृतमात्रका जलमात्रका अंकुरदेवता तथा क्षेत्रपालादि देवता सायुज्य होमांच कर्मणि स्वाहाकार बलिपूजन पूर्णाहुति वसोधारा महामंगल आरती वास्तुनिक्षेप कर्म कर्मंगत्वेन सूर्यादिनां ये ग्रहाः शुभ एकादश स्थानवता।